दशमस्कन्धः अथ चत्रिंशोऽध्यायः 36 chapter from श्लोका 26 आरभ्यतां धनुर्यागः चतुर्दश्यां यथा विधि विशसन्तु पशून्मेध्या भूतराजाय मीढुषे इत्याज्ञाप्यार्थतन्त्रज्ञ आहूय यदुपुङ्गवम् गृहीत्वा पाणिना पाणिम् ततो क्रूरम् उवाचः भो भो दानपते मह्यम् प्रियता मैत्रमादृतः नान्यः त्वत्तो हि ततमः विद्यते भोजवृष्टिषु अतस्त्वाम् आश्रितः सौम्य कार्यगौरवसाधनम् यथेन्द्रो विष्णुमाश्रित्य स्वार्थमध्यगमद्विभुः गच्छनन्दव्रजं तत्र सुतौ आनकदुन्दुभेः आसाते तौ इहानेन रथेन आनयमाचिरम् दृष्टः किल मे मृत्युः देवैर्वैकुण्ठसंश्रयैः तौ आनय समं गोपैः मन्दाते साभ्युपायनैः नन्दाते साभ्युपायनैः
किल मे मृत्युः देवैर्वैकुण्ठसंश्रयैः तौ आनय समं गोपैः नन्दाद्यैः साभ्युपायनैः घातयिष्य इहानीतौ घातयिष्यैहानीतौ कालकल्पेन हस्तिना विमुक्तौ ततो मल्लैः घातये वैद्युतोपमैः घातयिष्यैहानीतौ कालकल्पेन हस्तिना विनिमुक्तौ ततो मल्लैः घातये वैद्युतोपमैः तयोर्निगतयोस्तप्तान् वसुदेव पुरोगमान् तद्बन्धु निघनिष्यामि वृष्टिभोजदशार्हकान् वसुदेव पुरोगमान् तद्बन्धो निहनिष्यामि वृष्णिभोजदशार्हकान् उग्रसेनं च पितरम् उग्रसेनं च पितरम् कविरं राज्यकामुकम् तद्भातरं देवकं च ये चान्ये वित्तिशो मम उग्रसेनं च पितरम् स्थविरं राज्यकामुकम् तद्भ्रातरं देवकं च ये चान्ये विद्विषो मम ततश्च एषा महीमित्र भवित्री नष्टकण्टका जरासन्धो मम गुरुः विदोदयितः सखा ततश्च एषा महीमित्रा भवित्री नष्टकण्टका जरासन्धो मम गुरुः विदोदयितः सखा शम्बरो नरको बाणो मय्येव कृतसौहृदाः वैरहं सुरपक्षीयान् हत्वा भोक्ष्ये महीं नृपान् शम्बरो नरको बाणो मय्येव कृतसौहृदाः वैरहं सुरपक्षीयान् हत्वा भोक्ष्ये महीं नृपान् एतज्ज्ञात्वा नय क्षिप्रम् रामकृष्णो इहार्भकौ धनुर्मखनिरीक्षार्थम् द्रष्टुं यदुपुरश्रियम् एतज्ज्ञात्वा नय क्षिप्रम् रामकृष्णौ
उवाच अक्रूरौवाच राजन्मनीषितं सद्यक् राजन्मनीषितं सध्यत राजन्मनीषितं सध्यत तव स्वावद्यमार्जनम् तव स्वावद्यमार्जनम् तव स्वावद्यमार्जनम् सिद्ध्यसिद्ध्यो समं कुर्यात् सिद्ध्यसिद्ध्यो समं कुर्यात् सिद्ध्यसिद्ध्यो समं कुर्यात् दैवं हि फलसाधनम् दैवं हि फलसाधनम् दैवं हि फलसाधनम् अक्रूर उवाच राजन्मनीषितं सध्यत तव स्वावद्यमार्जनम् सिद्ध्यसिद्ध्यो समं कुर्यात् दैवं हि फलसाधनम् मनोरथान् करोत्युच्चैः मनोरथान् करोत्युच्चैः मनोरथान् करोत्युच्चैः यनो दैवहतानपि जनो दैवहतानपि जनो दैवहतानपि मुच्यते हर्षशोकाभ्याम् विद्यते हर्षशोकाभ्याम् विद्यते हर्षशोकाभ्याम् तथाप्याज्ञां करोमि ते तथाप्याज्ञां करोमि ते तथाप्याज्ञां करोमि ते मनोरथान् करोत्युच्चैः जनो दैवहतानपि विद्यते हर्षशोकाभ्याम् तथाप्याज्ञां करोमि ते श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच एवम् आदिश्य च अक्रूरम् एवम् आदिश्य च अक्रूरम् एवम् आदिश्य च अक्रूरम् मन्त्रिणश्च विसृज्य सः मन्त्रिणश्च विसृज्य सः मन्त्रिणश्च विसृज्य सः प्रविवेश गृहं कंसः प्रविवेशगृहं कंसः प्रविवेशगृहं कंसः तथा क्रूरः स्वमालयम् क्रूरः स्वमालयम् तथा क्रूरः स्वमालयम् श्रीशुक उवाच एवम् आदिश्य च अक्रूरम् मन्त्रिणश्च विसृज्य सः प्रविवेशगृहं कंसः तथा क्रूरः स्वमालयम् इति श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरसम्प्रेषणं नाम 36 पूर्वार्धे अक्रूरसम्प्रेषणं नाम 36 पूर्वार्धे अक्रूरसम्प्रेषणं नाम 36 इति श्रीमद्भागवते